अथ श्रीगुरुदेवाष्टकं संसारदावा नळलीढलोक त्राणाय कारुण्यघनाघनत्वं प्राप्तस्य कल्याणगुणानमस्य वन्दे गुरुश्रीचरणारविन्दं। महाप्रभो कीर्तननृत्यगीत वादित्यवाद्यं रोमाञ्चकम्पा सुतरङ्गभाजो वन्दे गुरुश्रीचरणारविन्दं। शिविग्रहाधन नित्य नानां शृङ्गारतमन्दिरमाजनादौ युक्तस्य भक्ता शनिपुञ्जतोऽपि वन्दे गुरुश्रीचरणारविन्दं। चतुर्वृद्धश्रीभगवत्प्रसादं स्वादनतृप्तान् हरिभक्तश्रवान् कृतैव तृप्ति भजतं सदैव वन्दे गुरुश्रीचरणारविन्दं। श्रीराधिमादि मयूरारपारो माधुर्यलीला गुणरूपनाम्नां प्रतीक्षणस्वादनलोलुपस्य वन्दे गुरुश्रीचरणारविन्दं। निकुञ्जजोन्नरतिकेलिसिद्धै जाजालिभिजुरूपनैक्षणीयां तथा धृताखादतिवल्लभास्य वन्दे गुरुश्रीचरणारविन्दं। साक्षादरितेन समस्तशास्त्री रुक्स्तथा एव सभि यद्रो प्रभुज्य प्रिय एव तस्य वन्दे गुरुश्रीचरणारविन्दं। यस्य प्रसादा भगवत्प्रसादं यस्य प्रसादान्न गतिकृतोऽपि धायिस्तुभ्यं तस्य यशो त्रिसन्ध्यं वन्दे गुरुश्रीचरणारविन्दं। श्रीमद्गुरुरष्टकमतदुर्जे ब्राह्मे मुहूर्ते पठति भजनान् जते स वृन्दावननाथ साक्षात् सर्वैवलभ्या जनुसन्तैव वन्दे गुरुश्रीचरणारविन्दं। वन्दे गुरुश्रीचरणारविन्दं।